क्रीडोऽनुसम्परिभ्यश्च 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 समवप्रविभ्यस्तः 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 प्रकाशनस्थेयाख्ययोश्च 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 उदोऽनूर्ध्वकर्मणि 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 उपान्मन्त्रकरणे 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 अकर्मकाच्च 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 उद्विभ्यान्तपः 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 आङोयमहनः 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 समोगं ऋच्छिप्रच्छिस्वरत्यर्तिश्रुविदिभ्यः समोगं ऋच्छिप्रच्छिस्वरत्यर्थिश्रुविदिभ्यः समोगं ऋच्छिप्रच्छिस्वरत्यर्थिश्रुविदिभ्यः निसमुपविभ्योऽह्वः निसमुपविभ्यो वः निसमुपविभ्यो वः स्पर्धायामाङः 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 गन्धनावक्षेपणसेवनसाहसिक्यप्रतियत्नप्रकथनोपयोगेषु कृञः गन्धनावक्षेपणसेवनसाहसिक्यप्रतियत्नप्रकथनोपयोगेषु क्रियः गन्धनावक्षेपणसेवनसाहसिक्यप्रतियत्नप्रकथनोपयोगेषु क्रियः अधेः प्रसहने अधेः प्रसहने अधेः प्रसहने वेश्शब्दकर्मणः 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 अकर्मकाच्च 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 सम्माननोत्सञ्जनाचार्यकरणज्ञानभृतिविगणनव्ययेषु नियः सम्माननोत्सञ्जनाचार्यकरणज्ञानभृतिविगणनव्ययेषु नियः सम्माननोत्सञ्जनाचार्यकरणज्ञानभृतिविगणनव्ययेषु नियः कर्तृस्थे चाशरीरे कर्मणि कर्तृस्थे चाशरीरे कर्मणि कर्तृस्थे चाशरीरे कर्मणि वृत्तिसर्गतायनेषु क्रमः वृत्तिसर्गतायनेषु क्रमः वृत्तिसर्गतायनेषु क्रमः उपपराभ्याम् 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 आङ उद्गमने आङ उद्गमने आङ उद्गमने